वागर्ताविव संप्रुक्तौ वागर्तः प्रतिपत्तये जगतः पितरौ वंदे पार्वती परमेश्वरौ श्री गुरुभ्यो नमः हरिः ओम। ईश्वरो गुरुरात्मेति मूर्ति भेद विभागिने व्योमवत् व्याप्त देहाय श्री दक्षिणामूर्तये नमः हरिः ओम। ओम गणानां त्वा गणपतिं हवामहे कविं कवीनां वमश्रवस्तवं ज्येष्ठराजं ब्रह्मणान् ब्रह्मणस्पदान् शृण्वन्नोतिभिः सीदसादनम् श्री महागणपतये नमः। ओम प्रणो देवी सरस्वती वाजे बिर्वाजिनीवती दीनामवित्यवतो आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञम् हवन् देवी जुजुषाणा घृताची शग्मान्नो वाच मुशति शृणोतु श्रीवाग्देव्यै नमः। ॐ ऐकपत्य सूक्तम् संग्रह अंगिरस तुच्छन्दः अग्निर्देवत ओम सम समिद्युवसे वृषण्णग्ने विश्वान्यर्य इलस्पदे समिद्यसे सनो वसून्याभर संगच्छद्वं संवदद्वं संवो मनां सिजानतां देवा भागं यथा पूर्वे संजानाना उपासते समानो मंत्रः समितिः समानी समानं मनसः चित्तमेषाम् समानं मन्त्रमिमन्त्रयेव समानेन वो हविषा जुहोमि समानीव आहूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वस्तु सहासते ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ भद्रं कर्णे विष्णुयाम देवाः भद्रं पश्ये माक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टु वागुंसस्तनुभिः व्यशेम देवहि तञ्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः। श्रीकृष्णार्पणमस्तु। धन्यवादः। अद्य मार्गशिरमासस्य मृगशिरनक्षत्रः भवति तदर्थम् इति वेदोक्तमन्त्रैः सर्वान् प्रार्थनां कृतवन्तः। धन्यवादाः आचार्य महोदय। बहु सम्यक् आसीत् महोदय। सम्यक् प्रदिश्यति महोदय। बहु सम्यक् आसीत्। धन्यवादः। एतानि मन्त्राणि ऋग्वेदतः वा? आम् सर्वाणि मन्त्राणि ऋग्वेदमेव। शान्तिमन्त्रम् एव यजुर्वेद विस्तरणेन कृतवान् भद्रङ्करणे। प्रारम्भं कुर्मः वा? चित्रः दृश्यते वा? I ask a couple of questions before the class or later or after the class? Mahodaya, can you repeat? Can I ask now? You have some questions? Yes. Regarding which topic? Regarding the numbers. Numbers.
Please go ahead. Okay. For 54, is it Chatuhu Panchashat or Chatush Panchashat? Chatush. Sha being a Murdhanya Sha. Yes, Chatush Panchashat. Okay, but for Shastihi, it will be Chatuhu. Chatuhu? Chatushi. Yes. Okay. So for 54, it is Chatushi is correct. Okay. Dhanyavada. The name Dinani. Today, tomorrow, day after tomorrow, iti vayam upayogam kurmah kila tha samskrita bhashayam api vayam vaktum shakyate asmabhi vaktum shakyate adya today adya aham patham pathami Shvaha bahihi gachhami. Parashvaha aham karyalayam gachhami. Praparashvaha day after tomorrow aham mandiram gachhami. Same way adya is today, hyaha yesterday, hyaha aham mandiram gatavati. Balakaha parahyaha pathashalam gatavan. Praparahyaha balakaha kridanganam gatavan. Like that. Then we have kalaha, morning, evening, iti vadamah kila, tatha prataha athava ushah kalaha, morning, sayam kalaha, evening, madhyanam, afternoon, idanim, now. Aham pratah kale sangeeta abhyasam karomi. Sayankale bhramanam karomi. Madhyane patham pathami. Tadanantaram. Vasaraha. Soma vasaraha. Mangala vasaraha. Buddha vasaraha, Guru vasaraha, Shukra vasaraha, Shani vasaraha, Ravi vasaraha. Can you please go back to the previous slide? Not this one, the kala. Okay, I'm just trying to understand kalaha versus pratakale. So when you use it in a sentence, then it will be pratakale, sayankale, madhyanne. So how do you use pratakalaha like in a sentence? Can you say a sentence with pratakalaha? Idanim pratah kalaha bhavati. Just now it is pratah kalaha like that. Thank you. Dhanyavada. Astu. Somavasare on Monday. Somavasare aham kinchit karyam karomi.
मंगलवासरे अहम मित्रम मिलामि मेलिष्यामि लाइक दैट वी विल हैव प्रैक्टिस सेशन आफ्टर दिस वंस वी कंप्लीट ऑल दीज थिंग्स सप्ताह वीक सप्ताहे सो फॉर प्रीवियस और लास्ट वीक गत सप्ताहे भागवत पारायणम आसीत आगामी सप्ताहे रामायण पारायणम भविष्यति लाइक दैट देन टुडे एक्चुअली टिल नाउ वी हैव लर्न्ड किम कुत्र कति क्वेश्चन वर्ड्स there are question words which are very important in Sanskritam. They are sapta kakaraah. Among them we have learned kim, kutra and kati. Can you all say one sentence each with kim, kutra, kati? Kaha also finish namale kaha also finish na? कह समय कह इज डिफरेंट किम शब्द प्रथमम दिस सप्त ककाराः किम कुत्र कति कदा कुतः कथम किमर्थम दीज आर द क्वेश्चन वर्ड्स आई कैन से भवतः किम करोति हां भवान किम करोति भवान किम करोति कति फलानि सन्ति कुत्र गच्छति सम्यक् क्रमेण गच्छामः इन द अल्फाबेटिकल ऑर्डर ओके अरुण महोदय प्रथमं अरुण महोदय वदति महोदय अनम्यूट हां You have already learned, no? Kim, kutra, kati. Use them and only three sentences you have to say. Kim, भवतः नाम किम् देन पुत्र भवान कुत्र गच्छति भवान कुत्र भवान कुत्र गच्छति देन कति भवता कति कति संगणकानि सन्ति कति लेखन्यः सन्ति कति लेखन्य सन्ति लेखन्यः लेखनी लेखन्यौ लेखन्यः अस्तु अग्रिमम् अरुण महोदयस्य अभवत् इदानीं क्रमेण गमनीयम् अनुपमा बालकः किं करोति ईश्वरः कुत्र सन्ति कुत्र अस्ति ईश्वरः कुत्र अस्ति सॉरी कुत्र अस्ति कति छात्राः सन्ति कति छात्राः अस्तु अग्रिमम्
वदतु अहम अहम वदामि हाँ भवत्या गृहं कुत्र अस्ति कुशलं किम् कति फलानि सन्ति अस्तु अग्रिम भवान् किं करोति भवत्याः कुत्र सन्ति भवती भवत्यः भवती कुत्र अस्ति यू कान्ट् राइट इट इन प्लूरल लाइक भवत्याः भवत्यः भवती भवत्यौ भवत्यः भवत्यः कुत्र सन्ति कति घट्टाः सन्ति घटाः अस्तु अग्रिमम् किं पृच्छामि प्रतिमा कुत्र अस्ति कति छात्रा अस्ति कति छात्राः सन्ति छात्राः सन्ति अग्रिमम् I'm next. I'm Gayatri. I'm sorry. Gayatri Mahode. Patashala Kutra Asti. Kutra Asti. Patashala Tatra Asti. Kalpana Mahode. Kim Karoti. Kalpana Mahode. Patami. अहम् अहं पाठं पठामि तदनन्तरं पठामि इति तत्तु इदानीं मास्तु यूस् ओन्ली वाट् यू हेव् लर्न्ड् अग्रिम ओके किम् इदानीम् अहं किं करोमि क्वश्चन् कुत्र मम दौहित्रस्य धनस्यूते कुत्र अस्ति धनस्यूतः कुत्र अस्ति धनसूतः कुत्र अस्ति एण्ड् कति कति नाणकानि सन्ति सम्यक् सम्यक् बहु सम्यक् अग्रिम ओके हर्ष किं पृच्छामि पर्वतः कुत्र अस्ति कति पाचिकाः सन्ति अग्रिमं कार्तिक् कुत्र कार्तिक् अस्तु किम् अद्य किं भविष्यति अद्य किं कार्यं भविष्यति अथवा वने कति वृक्षाः सन्ति वनं कुत्र अस्ति अग्रिमं कल्पना भवत्या नाम किं बालः कुत्र उपविशति कति वृक्षाः सन्ति कति वृक्षाः सन्ति भिक्षुकाः भिक्षुकाः अग्रिमं नक्षत्र कुत्र अस्ति कति दिनानि mm-hmm.
पुस्तकं कुत्र अस्ति किम किम प्रयोगं न अभवत् वा सः मयूरः अस्ति तथा न भवती किं लिखति भवती किं लिखति अग्रिमम् अग्रिमः कः गणेश महो भवतः अभवत् वा अस्तु तदनन्तरम् एम हा निर्मल महोदय एम इज लेफ्ट एम इज लेफ्ट अस्तु हा माधुरी किम एषः मयूरः अस्ति वा हां नदी कुत्र अस्ति कति चषकाः सन्ति माधुरी चषकाः राइट चषकाः चषकाः यस प्रवाचिकाः किम पठन्ति भक्तः कुत्र सन्ति कुत्र अस्ति कति ग्रन्थाः सन्ति सम्यक् अद्य भवतः किं करोति हा अद्य भवतः किं करोति भवान् किं करोति भवान् किं करोति पाठशाला कुत्र अस्ति सप्ताहे कति वासरः अस्ति सन्ति वासरः इत्यस्य किल वासरः सप्ताहे कति वासरः सन्ति अग्रिम आई एम लेफ्ट मैम हां हां वदतु छात्राः किं पठन्ति बालिकाः कुत्र गच्छन्ति कति पुस्तकानि अस्ति सन्ति कति पुस्तकानि कानि सन्ति अस्तु भवतः नाम किम् कति सङ्गणकानि सन्ति लता कुत्र अस्ति अद्य किं पुस्तकं पाठयति मम स्यूतः कुत्र अस्ति कति पेटिकाः सन्ति सम्यक् अग्रिमम् बालिकाः किं पश्यति बालिकाः बहुवचनं किल बालिकाः इति किं पश्यन्ति किं पश्यन्ति बालिका किं पश्यति राइट बालिका किं पश्यति उत्पीडिका कुत्र अस्ति कति गुलिकाः सन्ति अग्रिम शीघ्रं वदतु अग्रिमः कः
आगो मैम हाँ सो भवत्याह नाम किम और चित्रेह किम अस्ति कंदुकम कुत्र अस्ति कंदुकम अत्र अस्ति कति गुलिकाः सन्ति पञ्चविंशतिः गुलिकाः सन्ति पञ्चविंशति गुलिकाः ओके थैंक यू आई टेल पुत्री मम उपनेत्रं कुत्र अस्ति कति पुराणानि सन्ति भवति किं करोति हेलगोनिक्स में बालिकाः नाम किं बिडालः कुत्र अस्ति कति महिलाः सन्ति हेलगोनिक्स छात्रः किं वदति बालिका कुत्र गच्छति कति सप्ताह सन्ति सप्ताहः इत्यस्ति किल कति सप्ताहाः सन्ति अग्रिमम् अहं वदिष्यामि महोदय वेदार्थं रमेश भवत्याः नाम किं श्रीमन् संस्कृतेन कति पदानि सन्ति संस्कृते संस्कृते कति पदानि सन्ति इन संस्कृतम हाउ मेनी वर्ड्स आर अन्य कोऽपि अस्ति वा चले रीड हाँ किम प्रातः काले छात्रः किं पठति कुत्र मन्दिरः कुत्र अस्ति मन्दिरं कुत्र मन्दिरं कुत्र अस्ति कति अत्र कति पुस्तकाः सन्ति पुस्तकानि सन्ति पुस्तकानि सन्ति किम् अध्यापकः किं वदति वानरः कुत्र अस्ति कति उपनेत्राणि सन्ति सर्वेषाम् अभवत् वा मैसेल्फ मैडम हाँ भवान् त्वम् अग्रज किं करोति कंतकानि कुत्र सन्ति प्रथमवाक्यं पुनः वदतु महोदय भवान् त्वम् अग्रज किं करोति भवान् त्वम् इति न अच्छा भवान् अग्रज किं करोति इज इट राइट भवतः अग्रज भवान् किं करोति इति एव वदतु इदानीं भवतः इति न पठितवन्तः किल अतः भवान् किं करोति एव उपयोगं करोतु भवान् किं करोति कन्दुकानि कुत्र सन्ति कन्दुकानि कोम् ऐ वास् टेलिङ्ग् कन्दुकानि कुत्र सन्ति अनि कति तोरणानि सन्ति सम्यक् सप्त तोरणानि सन्ति सम्यक् सर्वेषाम् अभवत् वा आरती हा अस्तु भवान् किं पठति राम कुत्र अस्ति रामः कुत्र अस्ति ओके रामः कुत्र अस्ति
कति छात्राः अस्ति कति छात्राः सन्ति सन्ति मैसर भवत्याः नाम किम् किम् पुस्तकम् अस्ति वायुः कुत्र अस्ति कति फलानि सन्ति भवतः नाम किम् वायु कुत्र अस्ति फलानि तत्र सन्ति सर्वेषाम् अभवत् वा इदानीम् अग्रिम प्रश्नवाचकः कदा वेन् बालकः कदा पठति बालकः अद्य पठति बालकः रविवासरे पठति अथवा सः रविवासरे पठति बालिका कदा खेलति बालिका सायंकाले खेलति बालिका सायंकाले खेलति सा अष्टवादने खेलति फलं कदा पतति फलं प्रातःकाले पतति तत् ग्रीष्मकाले पतति इदानीं क्रमेण गच्छामः प्रथमम् अरुण महोदय पठतु अत्र लिखितमस्ति किञ्चित् महिला कदा वादयति कदा महिला कदा? महिला प्रातःकाले वादयति वादयति अग्रिमं ए ग्रूप् मध्ये ये के सन्ति ते सर्वे अमि बालकः कदा क्रीडति बालकः सायंकाले क्रीडति सम्यक् अनुपमं शिशुः कदा हसति शिशुः सर्वदा हसति शिशुः सर्वदा हसति आरती महोदये भवती अपि इदानीमेव वदतु आरती महोदये नास्ति वा अत्र शिशुकः कदा पाठयति शिक्षकः अद्य पाठयति महोदये एकः प्रश्नः why is it not अद्य टुडे इन टुडे अद्य इज एन अव्ययम् सो इट डजंट चेंज तदनन्तरं दीप्ति महोदये बालिका कदा प्रक्षालयति बालिका इदानीं प्रक्षालयति व्हाट डू यू मीन बाय इदानीं नाउ Now. Divya. Balakaha kada kridanti. Balakaha. Kridanti. Kridanti. Balakaha madhyane kridanti. You should be very clear. It is balakaha. So, while saying that dirgham should be uttered properly
ओके बालकाः कदा क्रीडन्ति बालकाः कदा क्रीडन्ति बालकाः मध्याह्ने क्रीडन्ति अग्रिम भक्ता कदा गच्छति भक्ताः प्रतिदिने प्रतिदिनं गच्छति हाँ तत्र भक्तः गच्छति वा भक्ताः गच्छन्ति वा भक्ताः कदा गच्छति गच्छन्ति गच्छन्ति भक्ता प्रतिदिने भक्ताः प्रतिदिने गच्छति प्रतिदिनं प्रतिदिनं गच्छन्ति धन्यवाद महोदय I have a question. Gachanti is going or coming? Gachanti is going. Agachanti is coming. Okay. Agrimaha ka? Balak Gayatri. Gayatri. Balakaha kada davanti. Balakaha pracha pancha. Pancha vadane, sorry. Balakaha पञ्चवादने धावन्ति अवगतं किल पञ्चवादने 5 o'clock when do they run 5 o'clock at 5 o'clock they run at 5 o'clock is the word pratidinam is also an avyaya I'm sorry aam mahodaya okay thanks It's my turn. Markataha kada kurdhanti. Markataha ekavadane kurdhanti. Kurdhanti. Agrimaha kaha? Ekavadam means? Ekavadane, 1 o'clock. At 1 o'clock. Okay. Markataha, they every day, they have some routine. So every day they... Jump at 1 o'clock. It's my turn. Meenaha kada taranti. Meenaha sarvada taranti. Meenaha sarvada taranti. They always keep swimming. Agrimaha kaha? Chhatra. Karotu. Chhatraha kada rachayanti. छात्राः रविवासरे रचयन्ति छात्राः कदा पठन्ति छात्राः द्विवादने पुस्तकं पठन्ति गायकाः कदा गायन्ति गायकाः शुक्रवासरे गायन्ति नर्तक्यः कदा नृत्यन्ति नर्तक्यः शनिवासरे नृत्यन्ति देयर आर सम नर्तकास आल्सो देयर कैन यू सी या सो यू कैन यूज फॉर देम आल्सो नर्तकाः नर्तकाः कदा नृत्यन्ति शनिवासरे नृत्यन्ति शुनकः कदा निद्राति शुनकः मध्याह्ने निद्राति शुनकः मध्याह्ने सो डॉग स्लीप्स ड्यूरिंग द डे टाइम और आफ्टरनून मैम सॉरी इट इज मध्याह्ने देयर इज अ नो इज इट आफ्टर हर यस कैन यू सी दिस हियर वन मध्याह्ने अहन् शब्दः सो मध्याह्ने इट विल बी मध्याह्ने अग्रिमः कोकिलः कदा कुञ्जति कूजति कूजति कोकिलः वसन्तकाले कूजति हा अस्तु हाउ डू यू ट्रांसलेट कूजति सिंग्स कूस
They say cuckoo bird coos, they say, no? Okay. Okay. Mayuraha kada nrutyati. Mayuraha varshakale nrutyati. Varshakale. Varshakale. Varshakale nrutyati. कमलं कदा विकसति कमलं प्रातः काले विकसति अग्रिमः कः निर्मल निर्मल महोदय वदतु रेलयानं कदा आगच्छति रेलयानं इदानीं आगच्छति किमर्थम् when will the train arthah kah when will the train come train come now agrimah kah kirayome ha mata mahi kada kathayati mata mahi shayan samaye kathayati What do you understand by this? Matamahi is grandma. When she Matamahi when tells the story, when she tells the story, she tells the story at bedtime. Aiko. कृषकः कदा कर्षति कृषकः प्रतिदिनं कर्षति when will the farmer when does the farmer plow every day अग्रिमः कः गजः कदा स्नाति गजः सर्वदा स्नाति व्हाट इज द मीनिंग ऑफ स्नाति बेदी टेकिंग बाथ आई गो सिंह कदा गर्जति सिंह उषः काले गर्जति उषः काले गर्जति आई गो पुत्री कदा अल्पाहारं स्वीकरोति प्रातःकाले अष्टवादने अहम् अल्पाहारं स्वीकरोमि I'll go next. Janaha kada davanti. Janaha pratakale davanti. Balakaha kada japanti. Balakaha pratakale japanti. Agrimaha. गुरु सर्वदा बोधयति व्हाट इज द मीनिंग ऑफ बोधयति प्रीचस गुड एडवाइस यू कैन से बोध छात्राः कदा लिखन्ति छात्राः प्रतिदिनं लिखन्ति बालकाः कदा हसन्ति बालकाः सर्वदा हसन्ति मीनाक्षी महोदय वै वै डिड यू नॉट जॉइन युवर ग्रुप ऑफ एम महोदय दैट टाइम लाइक
what to say, some S people came and then T people came. Okay. So I was also like puzzled. So I request you to make a list or something so that we don't need to worry. Like I have to find out. No, no. It goes in an order. So once A people are finished, next people, next group of people should come like that. So yes, can I make sometimes a suggestion? Some people just skip and they jump like two, three letters ahead. Okay. Mahadev, can I make a suggestion? They can number that, you know, like 1, 2, 3, so they know who is the previous person. Okay. Like school, we need to prepare attendance. No, in the name itself. I think we should remember the name of the person and we should know that, I'm going after her, Prasadji. Yeah. So like that. And after me, maybe Hina. Yeah. If we can remember like this, then it will be easy. Yes. Then it won't be. Yes. Yeah. It won't be a problem. We will bring it, bring that order. Yeah. So, agrimaha kaha? Is there any way to know what are which are the words which are avyaya? We will teach them. You please, you must have patience. Huh? Okay. We must go in order. Because it came in this group. Okay. Because the avyayas don't change. So it did come in this group. That's of why course, but I have to teach here. When we are saying the every day, when we are teaching days, then I have to say no, otherwise it would be left out. It will feel bad if we leave it. Okay. That's why we have included that here. But about avyayas, we will do later. When that part comes, we will explain again. Astu. Agrimaha kaha? Everybody over? अस्तु पुनः ए ग्रुप एव शिशवः कदा हसन्ति शिशवः सर्वदा हसन्ति धन्यवादः जनाः कदा आरोहन्ति जनाः ग्रीष्मकाले आरोहन्ति ग्रीष्मकालः इत्युक्ते समर आरोहन्ति इज आरोहन्ति क्लाइंब ट्रेक क्लाइंब अप अवरोहन्ति क्लाइंब डाउन बालिका कथा कूर्दन्ति कूर्दन्ति बालिका सर्वदा कूर्दन्ति अस्तु इदानीं वयं एतत् सर्वं पठितवन्तः कः सः कः अथवा एषः कः सः इत्युक्ते दूरे तिष्ठति तस्य कृते वयं सः इति उपयोगं कुर्मः येषः इत्युक्ते समीपे अस्ति येषः बालकः येषः चषकः येषः स्यूतः तथा एव का सा का सा बालिका दूरे तिष्ठति येषा का येषा लेखनी येषा अंकनी एषा दर्वी समीपे तदनन्तरं किं तत् किं तत् कन्दुकं दूरे समीपे अस्ति चेत् एतत् पुस्तकं तदनन्तरं हा पुस्तकं अस्ति वा आम पुस्तकम् अस्ति
लेखनी अस्ति वा लेखनी नास्ति ना लेखनी नास्ति पुनः बालकः कुत्र अस्ति बालकः तत्र अस्ति संगणकम् अत्र अस्ति मंदिरम अन्यत्र अस्ति देवः सर्वत्र अस्ति तदनन्तरं कति कति लेखन्यः सन्ति पंच लेखन्यः सन्ति अष्ट पुस्तकानि सन्ति एकादश छात्राः सन्ति तदनन्तरं अद्य वयं किं पठितवन्तः कदा वेन् कदा प्रश्नस्य उत्तरं भविष्यति अद्य श्वः प्रातःकाले इत्यादि अस्तु व्हाट इज द मीनिंग ऑफ श्वः श्वः टुमारो ओके थैंक यू पठन्तु अग्रिमः कः पर्वताः ते पर्वताः दूरे सन्ति ते पर्वताः एते शुनकाः समीपस्थाः समीपे सन्ति अतः एते शुनकाः ये मयूराः ते मयूराः एते वृक्षाः एते छात्राः दूरस्थाः दूरे तिष्ठन्ति अतः ते छात्राः यदि ते समीपे तिष्ठन्ति समीपे उपविशन्ति तदा एते छात्राः इति वक्तव्यम् अवगतं वा ते बालकाः एते बालकाः if they are very close to you you can say within your reach then you can say ete te krishakaah ete krishakaah no how come you went in ete no it's my turn ete ओके एते कृषकाः एते मंदिरम रथा सॉरी एते रथाः एते सैनिकाः सिंहाः व्याघ्रः टाइगर ते सिंहः सिंहाः सिंहाः सम्यक् यू शुड नॉट हेजिटेट व्हाइल प्रोनाउंसिंग द विसर्ग So in pullinga it is saha ekavachane te bahuvachane
येषः एकवचने एते बहुवचने इदानीं स्त्रीलिङ्गे अग्रिमः कः हा दिव्या दिव्या अभवत् किल दीप्ति महोदय अभवत् वा I think we jumped a lot. oh. Harsha Mahodaya Vadatu. Harsha Kalpana. I think they're all done, I guess. Taha Mahilaha. Ha. Eta Balikaha. Ha. Ha. Agrimaha Kaha. Taha Veenaha. अग्रिमः एताः रोटिकाः अग्रिमः कः अग्रिमः कः शीघ्रं शीघ्रं वदन्तु मीनाक्षी माधुरी एताः चटकाः ताः गुलिकाः ताः नद्यः एताः लेखन्यः एताः लेखन्यः ताः लेखन्यः अंकन्यः ताः अंकन्यः एताः दर्व्यः सा दूरस्थे स्त्रीलिङ्गे तस्य बहुवचनं ताः सा ताः ताः बालिकाः ताः नद्यः एषा नियरर् आब्जेक्ट्स् इन् स्त्रीलिङ्गम् एताः वीणाः एषा एताः एषा वीणा एताः बहुवचनम् एताः वीणाः अग्रिमं नपुंसकलिङ्गे तानि वनानि अग्रिमः एतानि व्यजनानि एतानि व्यजनानि अग्रिमः कः शीघ्रं शीघ्रं वदन्तु एता युतकानि तानि युतकानि तानि युतकानि अग्रिमः कः अग्रिमः एस् एस् अक्षरतः एतानि कङ्काणि कङ्कतानि किल कङ्कतं कङ्कतानि एतानि कङ्कतानि हा
तानी फलानी एतानी फलानी दिस विल बी तानी नो और एतानी द हैंड इज वेरी क्लोज टू दिस हां ओके यू शुड ऑब्जर्व वेयर दिस हैंड इज शोइंग ओके एतानी फलानी I go, ma'am. Huh? Etani sanga sanga sangani sangana kani. Etani. Etani. Chatrani. Chatrani. one minute, the previous one should be tatani, sangalani, the hand is far away, it should be tani, yes, very good, why nobody noticed, I was feeling bad tani एतानि छात्राणि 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 तानि फलानि पुष्पाणि तानि पुष्पाणि एतानि मन्दिराणि तत् नपुंसकलिङ्गे पुल्लिङ्गे किम् अभवत् सः ते एषः एते स्त्रीलिङ्गे किम् अस्ति किम् आसीत् सा तदनन्तरं एतानि कमलानि एतानि छत्राणि तानि नक्षत्राणि तानि फलानि तानि पुस्तकानि वा हा इदानीम् एक क्रमेण गच्छन्तु वदतु महोदय तदानि वृक्षाणि नो वृक्षः पुल्लिङ्गानि वृक्षः पुल्लिङ्गं किल यू शुड् रिमेम्बर् दीस् इत्यस्ति किल अतः सः वृक्षाः ते इत्युक्ते एताः वृक्षाः नो नो एते वृक्षाः अग्रिमः कः सः एव वदति सुन्दरी महोदये इदानीम् उक्तवती तदनन्तरं कः अस्ति एते छात्राः न न सुन्दरी महोदये भवत्याः अभवत् अग्रिमः छात्रः
एते ह छात्र हाँ दोज इति अस्ति किल ओ हाँ ते छात्राः या ते छात्राः दोज इति अस्ति अग्रिमः अग्रिमः कः सोनल वा संदीप या यू गो अहेड संदीप संदीप महोदय वदतु ते आसन दाह सम्यक् अग्रिमः ते it will be ete I forgot what you say for lights deepa ha deepa ete deepaha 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 agrimah sukanya va yeah I'll try ma'am it's sparrows I forgot right? chataka ete chatakaah ete va ete chataka iti strilingam va pullingam va chataka strilingam asti kila ete chataka एवं वा किमर्थम एताः इति किमर्थम बहुवचनं स्त्रीलिङ्गं स्त्रीलिङ्गे बहुवचने बहुवचने एषा एताः इति पुल्लिङ्गं किन्तु वयं चटका इति स्त्रीलिङ्गे पठितवन्तः किल अतः तस्य एव उपयोगं करणीयम् तत्तु भविष्यति अग्रिमः अग्रिमः कः निरञ्जनः वा निरञ्जनमहोदय ते पताकाः कः वदति कः कः वक्तुम् इच्छति नपुंसकलिङ्गं न न न पताकाः रमेश महोदय भवान् वदतु ताः पताकाः किमर्थम् दोस् आर् फ्लैग्स् बट् वै ताः इति किमर्थम् स्त्रीलिङ्गे महोदय स्त्रीलिङ्गे अस्तु अग्रिमं कः वदति केन वी से ध्वजः आल्सो ध्वजः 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 पुल्लिङ्गे या इज दैट आल्सो करेक्ट राइट आई मीन द वर्ड फॉर फ्लैग यस टॉम ताः महिलाः ताः वा
बीज इति अस्ति किल ओ दी एताः महिलाः सर हां सो यू मस्ट कीप ऑब्जर्विंग दीस दोस दिस दैट अस्तु योगेश महोदय वा अग्रिमः अग्रिमः कः तानि लेखन्यः तानि वा लेखनी लेखनी इति लेखन्यः लेखन्यः सम्यक् किन्तु लेखनी शब्दः पुल्लिङ्गः वा स्त्रीलिङ्गः वा नपुंसकलिङ्गे वा स्त्रीलिङ्गः स्त्रीलिङ्गः इत्युक्ते तत्र किं वक्तव्यम् एताः एताः इत्युक्ते दीस् दोस् इत्युक्ते ताः लेखन्यः अग्रिमः कः मुरलीधरन् महोदय भवान् उक्तवान् वा I am here. I didn't hear your voice. No. No, in order I said earlier. Now. Okay. Oh, if you have said, okay, no problem. Then. No, no. Now, currently, I did not say anything. Okay. Okay. So, then. Those ball, I forgot. Okay. Kandukam. Kandukam. Kandukani. Kandukani. Those. ते कंदुकानि ते दंदुकानिया सॉरी सॉरी ते दंदुकानिया तानि तानि कंदुकानि तानि कंदुकानि अग्रिम ओके नव नवम सगलिंगम फलानि तानि माधवी महोदय भवति वदतु अग्रिमम These shirts. Etani yutakani. Agrimam. These combs. Etani kankatani. Agrimaha. Ma'am, I'm unable to see what's after that. Yes, yes. These combs. Yeah. Gardens it is. Okay. Astu. अस्तु इदानीं अन्य एतदेव एवमेव अन्यः कः सः कः सः बालकः इति वदन्ति किल ते के ते बालकाः एवं वाट् यु हेव् टु डू इस् ऐ विल् क्लोस् दिस् विण्डो यु हेव् टु से सः कः इति यु हेव् टु आस्क् इन् युवर् ग्रूप् ए ग्रूप् प्लीस् स्टार्ट् अरुण् महोदय यु आस्क् ओन्ली पुल्लिङ्गशब्द युवर् इन् युवर् ग्रूप् दे विल् आन्सर् वन् बै वन् फस्ट् यु विल् आस्क् सः कः देन् ते के देन् एते के देन् एषः कः एते के अनुपमा अमी आर्ति वन् आफ् यु प्लीस् आन्सर् सः बालकः
You ask the next person in your group. Saha kaha? Saha? Rajatah. Rajakaha. Anupama mahode? Teke. Ami mahode? Te chalakaha. So you know, kaha is for ekavachanam. K is for bahuvachanam in pullingam. Okay. Agrimam. H group. G group madhye Ganesh mahodaya asti. गायत्री महोदय अस्ति तदनन्तरं दीप्ति दिव्या ते अपि जी ग्रुप मध्ये एव ते के गायत्री महोदय ते बिडालः इति नास्ति ते सः बिडालः ते बिडालः बिडालाः बिडालाः दीप्ति महोदय सह गणेश महोदय सह कह म्यूटेड सह गायक अनदर वन पर्सन इज देयर पर्सन नेम दिव्या दिव्या महोदय ते कह ते के ते शिका हा शिक्षका हा अस्तु इदानीं हेच ग्रुप हेच एंड के सह कह हरप्रसाद महोदयं पृच्छतु दिव्या हरप्रसाद महोदय सः कः सः शुकः हाय इशदास को इन योर ग्रुप हीना इज देयर एन कार्तिक महोदय कल्पना हर्ष हर्ष ते के ते गायकाः कार्तिक महोदयं पृच्छतु कार्तिक महोदय सः कः धन्यवाद हर्ष महोदय सः शिशुः अस्तु कल्पना महोदय ताः कः यवादः ताः अश्वः अश्वः पुल्लिङ्गम् अस्ति किल महोदयः किं पृष्टवान् ताः यु शुड् बि अलर्ट् ताः लेखन्यः लेखन्यः धन्यवादः
Tina Mahodaya. Te Chhatraha. Harsha Mahodaya. Te ke. Te Pachikaha. Te Pachikaha va, Taha Pachikaha va. Oh, sorry. Taha Pachikaha. Astu. Agrimam. M group. M group madhye. Madhuri Madhavi. Murali Dharan. Meenakshi. माधवी महोदय ते के ते गजाः मीनाक्षी महोदय सः कः सा तत्का माधुरी महोदय एता के एते शुनकाः हा अग्रिमम् एन एंड पी निर्मल निरंजन प्रीति हा मायसेल्फ डायरेक्टर ओ ओ अस्तु अस्तु महोदय वदतु वदतु सह कह ask निरंजन सह कह सह कृषक Next, I have to ask somebody. Nirmal Mahadev. Yete ka? Yete ke. Ke, yete ke. Yete balakaha Niranjan Mahadev. Mahadev, Preeti Mahadev, I'm prachatu. Preeti Mahadev. Yete ka? एते का इति नास्ति महोदय एते के एते के एते लिपिकाराः प्रिया अस्ति भवत्याः प्रिया महोदये एते के एते नगरपालिकाः नगरपालकाः एते नगरपालकाः अस्तु यस ग्रुप मध्ये इदानीं सोनल शीला सुकन्या सुंदर सोनल महोदय एते के एते रीटा अपि तत्र एव भवतु यस रीटा महोदय ओके एते के एते नर्तकाः कैन आई आस्क फॉर नपुंसकलिंग तानि कानि ओके सुकन्या महोदय तानि कन्दुकानि सुंदरी महोदय एते के धन्यवादः एते वृक्षाः हाँ
यार बाकी हाँ रीटा रमेश संति योगेश महोदय एतानि का महोदय एतानि पुस्तकानि सम्यक् योगेश महोदयमपि पृच्छति रमेश महोदय अस्ति योगेश रमेश महोदय एते के एते कपयः योगेश महोदय एतानि कानि धन्यवाद महोदय एतानि पुस्तकानि रीटा महोदय सह कः महोदय सह बालकः आई हैव डन हां शुड आई आस्क हां आई थिंक एवरीबॉडी इज कवर्ड नो आई लेफ्ट शीला हां शीला महोदय हां हां रीटा महोदय शीला महोदयां पृच्छतु शीला महोदय तानि कानि एतानि पर्णानि संदीप महोदय पृच्छतु शीला महोदय संदीप महोदय सह कः सह छात्रः ऑल डन Sandeep Mahodaya, you can ask somebody else. Because you too need to ask. No? You must practice that also. Okay. Ask anybody. Niranjan Mahodaya, Tani Kani. Tani Sandana Kani. Samir. Idhanim, you have now understood how to practice sentences every day. Even if you don't have anybody to talk to, you practice the dialogues of both people. Write down 10 sentences and each in pullingam, strilingam and napumsakalingam for nearer and farther. Like saha yeshaha te ete sa taha एषा एताः तत् तानि एतत् एतानि लैक् दट् इफ् यु प्राक्टिस् लैक् दट् इन् द नेक्स्ट् क्लास् यु विल् बि एबल् टु डू फास्टर् ओके अन्लेस् यु ट्रै टु स्पीक् इट्स् नाट् पासिबल् टु टाक् फ्लूयेण्ट्लि How a child learns, it doesn't, even if people laugh at the child, he doesn't care. His focus is to learn, isn't it? Same way, our focus should also be to practice well. Okay, if we keep hesitating, whether I should use yeshaha, should I use taha? Don't worry. You write down and practice initially. Afterwards, after a certain stage, automatically you will be able to do without any preparation. Yes. It is up to you. Yes. Huh? It is up to you how to practice. Ma'am, one question. ATK, who are these? And ATK, who or what are these? It is the same question you ask? ATE is for pullingam only. You cannot use it for napumsakalingam. ETANI is for napumsakalingam. That cannot be used for pullingam. Sanskritam is but very on the screen that you had shared, it was there. That's why I had that doubt. Which? The last one, no? That prashna, huh? Here. Huh. Ete kapaya. Ete gaika. The next one. Etani kani.
Where did you find that? No, the first. Huh? Can you just go or the first one? No, that pullinga one. Here. Hmm. See in this. ATK. Who? What are these? Huh. See in English these. This, that, like that we use, no? In Sanskritam, okay. It is yeshaha, yete, like that. So that's why don't go with, try as okay. far as possible. Go okay. along with Sanskritam with your native language. Like if you are speaking okay. Gujarati, you try to understand in Gujarati instead of English. Okay, okay. Many times it so happens. In English, it would be different. In our languages, it would be different. It is actually. Hmm. Okay, English only for up to a certain level. Then you should be able to do with Sanskritam only. Ma'am, Acharya Mahode, how to identify neuter gender, means napunsak linga and pullinga? How to differentiate? Idanim my doubt comes from parvatah and mandirah. Ha, mandiram, mandiram iti napumsakalingam. Then how to identify this? Initially, you have to learn whatever we have taught you. Only try to remember those things. Every day, if you keep on revising, you will be able to remember well. Gradually, your memory will expand. Okay, I have to memorize means. Generally, if it ends with im, it is napumsakalingam, right? Huh? What? Mandram. Mandram is, mandiram. It ends with im. Most of the cases, of it comes In general. But there are also special cases. So, yes. You should not say all words which end in makaram, they are all napumsakar. You can't say like that. Okay. And one more thing I wanted to tell while seeing your let me just a minute. The while writing, it's we have seen some numbers while writing 1 and 2, how you write that's the difference is not very clear. So please go through the slides once again, and while writing be extremely careful. There is a difference between 1 and 2. Yeah, it is closed and not most. Yes, you must note the difference well and then write. It is very I generally have I try a lot. I don't know, I'm always stuck with writing 1 and 2 in Hindi. I've been practicing a lot. I always get very stuck with that. I don't know how to okay. rectify that. Okay, that with practice only it will come. Okay, how now while writing English English or Roman numbers, do you have any problem with that? You don't have. Why? You have practiced well, no? Same. Yeah. Way. Yeah. Here yeah. also. You I must think try. Every day, at least 1 to 0 to 9, you should practice. Yes, yes. Every day, if you practice, it takes how much time will it I take? I think within 1 week. Yeah. Okay. That was the thing. And Sheila Mahodaya, I wanted to talk to you. I have messaged you. I'm waiting for you to call me whenever you have time. Okay. Please call me. Yeah. Yeah. Thank you. I have a question. Mahode. For what do you say for 38? Ashta Trimshat. Is it Ashta or Ashta? Ashta Trimshat. No, you said Ashta in the last class also. But the textbook says it is Ashta Trimshat, yes, yes. From 40 onwards, there is no Dirgha. 48. Yeah.
up to 38 it is ashtatrimisha. Yeah. Okay. महोदय एक शंका पृच्छामि वासरे वासरे द बेबी ऑफ काउ इज आल्सो कॉल्ड वासरे सो व्हाट वी कॉल इट इन संस्कृत वत्स ओके बट वत्स वी कॉल फॉर द ह्यूमन बेबी राइट नॉट फॉर द काउ बेबी नो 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 फॉर दैट शावकः इत्यपि अस्ति Shavakaha is baby, but it is not used for all. Shuka Shavakaha iti for okay. Kid. But it My depends. Confusion may be because of in Marathi we call the baby of cow Vasaru. Vasara. Vatsa. Vatsa in Sanskrit. Okay. And one more doubt. In the homework 4, it was not homework 3, it was not clear whether we have covered and what exactly we have to do from RSS book. Oh, okay. But somebody must have done, no? Anybody can clarify about that? Who Which has one done? Is, what is the question? The RSS book 243 244 pages. I did that. Yes. 243 to 249. Right. To write the numbers. Yeah. I did. Which one you have doubt? Yeah, that one. So I find it is something different which we have not covered. Something like that. No. It is the numbers. Eka. What he wrote, Banu Mahodaya said was. From 1 to 4, you can neglect it. In the sense, the which one is he? I'm sorry. No, RSS D1. Yes, RSS D1. RSS D1 P2. Yeah, just write the numbers. You want.